ओम श्री गुरुभ्यो नमः हरि ओम आगमार्थं देवानां रक्षतां गुरुघण्टारवन्नित्यं देवताह्वानलाञ्छनम् एष रक्षो हर श्रीमान् धर्माधर्मनाथः अनेन घण्टामभ्यर्चावादयेत्तां मनोहरं देहो देवालयः प्रोक्तो जीवो देवस्वनाशः यजेरज्ञातनिर्माल्यं सोऽहं भावेन पूजयेत् उत्तप्तो जलकान्तनेन रचितं तुङ्गाङ्गरङ्गस्थलं शुद्धस्थाटिकवृत्तिका विलसति स्तम्भैश्चहैमेषुवैः द्वारैश्चामररत्नाजगशते शोभामहिमण्डलैः तत्राग्निरङ्गवलैः प्रोद्भासते स्वस्तिकैः मुक्ताजालविलम्ब्रमण्डपयुधैश्चरेष्ठसोपानकैः नानारत्नविलम्बैश्चकलशैरत्यन्तरोभामकं माणिक्योज्ज्वलदीपदे पृच्छते लक्ष्मीविलासार्पणं ध्यायेन्मण्डपवर्तनेषु कलशे एवं साधकः मण्डपं ध्यात्वा द्वारपालकपूजां करिष्ये। ओं पूर्वद्वारे द्वारश्रीमः धात्रे नमः विधात्रे नमः दक्षिणद्वारे द्वारश्रीमः तन्दाय नमः कुतन्दाय नमः पश्चिमद्वारे द्वारश्रीमः ध्वजाय नमः विजयाय नमः उत्तरद्वारे द्वारश्रीमः शङ्खनिधये नमः पुष्पनिधये नमः द्वारपालकपूजां समर्पयामि। ओं ह्रीं परमात्माद्यशेन गुरुपारम्यक्रमेण स्वगुरुपादाम्बुजं यावत्ता प्रणौमि आसनमन्त्रस्य पृथिव्याः मेरुपृष्ठऋषिः सुतलं छन्दः कुर्मो देवता आधारशक्तिकमलासनाय नमः पृथ्व्या धृतावोकादेवित्वमुष्टनाधृता पुञ्जधानयवान् देवी पवित्रं गुरुशासनं कूर्मासनाय नमः अपसर्पन्नुते भूता ये भूता भूमि संस्थिताः ये भूता विघ्नकर्तारस्तेन शन्दुर्वाद्यनादीक्ष्णदमष्टमः काजाकल्पान्तदहनोपमाभैरवाय नमस्तुभ्यमनुज्ञानं धातुमर्हसि अपक्रामन्तभूताद्या सर्वे ते भूमिभाटकाः सर्वेषां विरोधेन ब्रह्मकर्मसमारभे। ॐ क्षं ब्रं लं यम् अस्त्राय फट् ॐ गुरुभ्यो नमः गङ्गणपतये नमः दुर्गा जीवाक्षं क्षेत्रपालान्वकं सरस्वतीर्मां परमात्मने नमस्य परब्रह्मर्षिः गायत्री छन्दः परब्रह्म परमात्मा देवता प्राणायामे विनियोगः ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम्। ओमापो ज्योतिरोदं ब्रह्मभूद्भुवस्वरों ओं नमो नारायणाय गंगाद्या सर्वतीर्थाः सन्निहिताः सन्तु श्रीगंगे श्रीभागीरथे तच्छञ्जोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्वनः स्वस्तिर्मानुडेभ्यः ऊर्ध्वन्दिगादुभयश्रमिण्डो सुभरे शञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। आत्मशरीरशुद्धिरस्तु कलशार्चनं करिष्ये। कलशस्य मुखे विष्णुकण्ठे रुद्रसमाहिताः पुने तत्र स्थितो ब्रह्मार्थे मातृगणास्वाः क्षुसागराद्वीपावम्बराः ऋग्वेदोऽथ यजुर्वेदसामवेदो ह्यधर्मणः अङ्गैश्च सैना सर्वे कलहं समाहिताः अत्र गायत्री सावित्री शान्तष्टकरी तथा आयान्तु मम देहस्य द्रुतक्षयकारकाः सर्वे समुद्राश्रितस्तीर्थानि प्रदानदाः गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धुकावेदे जलेऽस्मिन् सन्निधिं कुरु कलशदेवताभ्यो नमः। ध्यान आवाहनादि षोडशोपचारपूजाः समर्पयामि। स्वदक्षिणदिग्भागे भूमौ चतुरस्रमण्डलं कृत्वा व्यापकमण्डलाय नमः इति सम्पूज्य प्रक्षालितमाधारं शङ्खं निधाय ॐ इति प्रणवेन जलमापूर्य शङ्खाय नमः चक्राय नाक्षं नरभीभवाटं भवते भव शङ्खं चन्द्रार्कदैवत्यं मध्ये ब्रह्मदेवताष्ठे तावतिस्तत्र अग्रे गङ्गा सरस्वती पाञ्चजन्यायुभ्यः पद्मगर्भाय देवीः तन्नशङ्करोर्यात् पाञ्चजन्यायुभ्यः पद्मगर्भाय देवीः तन्नशङ्करोर्यात् पाञ्चजन्यायुभ्यः पद्मगर्भाय देवीः तन्नशङ्करोर्यात् त्रैलोक्याम्यानि वासुदेवस्याज्ञाशङ्खे चन्द्राजेन्द्र तस्मात् शङ्खं प्रभूजते सम्पुरा सागरोत्पन्नवष्टुना विजयतीर्क्षात्तं देव सर्वदेवानां पाञ्चन्दमस्ते भादेवादनातीरंशि चिन्ते सहस्रात् अनाथेन पाताले पाञ्चजनमुष्टे विलयञ्जान्ति पापानि हिमवद्भास्लोते दर्शनानि रङ्गस्य किं पुनस्परशनेन तोत्ता शङ्खङ्ग्रे कृत्तां त्रैवेदो वैष्णवे स्नापित गोविन्दं तस्य मण्डलमन्तकं शङ्खतीर्थं कलशोदकेङ्गं निक्षिप्य देवस्य मूर्धस्त्रिः प्रोक्ष पूजो पूर्णं प्रोक्ष आत्मानं प्रोक्ष शङ्खपति सन्तोषं भ्रातरं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्मात्यायुतं दहेत्। ॐ भोदीपदेवीरूपस्त्वं कर्मसाक्षीः विग्रहकृत यावत् कर्मसमाप्तिः स्यात् तावत्त्वं सुत्रो भव। दीपाधारयन्त्राय नमः महालक्ष्मी नमः गृहोपचारपूजाः समर्पयामि। आत्मने नमः अन्तरात् परमात्मने नमः गन्धपुष्पाक्षतधूपदीपनिवेद्य नमस्कारादि सर्वोपचारपूजाः समर्पयामि। अद्य पूर्वोच्चरित एवं गुणविशेषणविशिष्टायां शुभतिथौ करिष्यमाणकर्मणः निर्विघ्नेन विरमाप्त्यर्थं श्रीमहागणपतिप्रसादसिद्ध्यर्थं महागणपतिपूजां करिष्ये। हस्ते दूर्वाक्षतां गृहीत्वा गणपतिं ध्यायेत्। ॐ गणानां त्वा गणपतिं भवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदा नश्चिन्वन्नोतिविश्रीरसादनं श्रीविघ्नेश्वराय नमः। ॐ भूर्णपतिमावाह्यामि ॐ भवागणपतिमावाह्यामि ॐ स्वः गणपतिमावाह्यामि ॐ भूर्भुवस्वः श्रीमहागणपतिम् आवाह्यामि आवाहित महागणपते नमः। ध्यानं समर्पयामि आवाहनं समर्पयामि पात्रं समर्पयामि अर्घ्यं समर्पयामि आचमनं समर्पयामि स्नानं समर्पयामि वस्त्रं समर्पयामि उपवीतं समर्पयामि आवरणं समर्पयामि गन्धपुष्पाक्षतां समर्पयामि नामपूजां करिष्ये।
ओम सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लंबोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः फालचन्द्राय नमः गजाननाय नमः महागणपतये नमः द्वादशनामपूजां समर्पयामि वनस्पतिरसोत्पन्नो गन्धाढ्यो धूप उत्तमः आग्नेयस्रवदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि धूपमाघ्रापयामि साध्यं प्रगद्धुमन्यधागोरिदं मया दीपं ग्रहाणवेशत्रैलोक्यतिमिरापः दीपं वर्षयामि नैवेद्यार्थे ॐ तत्सवितुर्वरेण्यं भर्गो दिवसनिमिः दियो यो नः प्रचोदयात् अमृती भव सत्यं त्वर्तेन परिञ्जामि महागणपतये नमः नैवेद्यार्थेन कदलीफलं च महानैवेद्यं निवेदयामि तत्सर्वतमस्तु अमृतोपस्महे स्वाहा ॐ प्राणाय स्वाहा ॐ उपानाय स्वाहा ॐ ज्ञानाय स्वाहा ॐ दानाय स्वाहा ॐ प्राणाय स्वाहा ॐ ब्रह्मणे स्वाहा कृपया विरक्षिणाब्ध्यवाणीयं समर्पयामि समर्पित कदलीफलं च महानैवेद्यं विसर्जयामि तृप्तिरस्तु कुम्भोदराय नमः तृप्तिरस्तु सकलाराधनईश्वर्तितमस्तु क्षेत्रस्याधिपतिं प्रार्थयेत् ॐ क्षेत्रस्य पतिनामजगं हितेन विजांसि गामश्वं पोषयुक्तासनो वृणादीर्षे क्षेत्रपालाय नमः वास्तोष्पदे प्रतजानीह्यस्मान् स्वावेशो नमीवो भवानः यत्त्वेव हे प्रतिदन्दो दुरस्पशन्न एधिपदे सन्तुष्पदे अमीवहावास्तोष्पदे विश्वारूपाण्याभिषन् सखा सुषेव एदिनः गणपतिक्षेत्रपालवास्तोष्पदिभ्यां नमः प्रार्थयामि नमस्करोमि ॐ सुमुखश्चीकरन्दश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रोगजाननः द्वादशैतानि नामानि स्फुटे शून्यार्हि विद्यारम्भे विवाहे प्रवेशे ऋतुमेधसा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य निराजते शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ॐ स्वस्ति श्रीकृष्णकृष्णाद्य भगवतो महापुरुषस्य वासुदेवस्य विष्णोराज्ञया प्रवर्तमानस्य ब्रह्मणः द्वितीयवराध्यश्वेतवराह कृपया वैवस्वतमनन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे महामेरोर्दक्षिणे पार्श्वे गोदावर्याः गोकर्णमण्डले शालिवाहनवर्षेव उद्धावतारे अस्मिन् वर्तमानेन व्यावहारिके प्रभवारि षष्टिर्मत्सराणां मध्ये क्रोधिना ब्रह्मत्सरस्य उत्तरायणे ग्रीष्मऋतौ आषाढमासे शुक्लपक्षे अद्य पञ्चम्यां तिथौ सौम्यवासरयुक्तायां शुभवार शुभयोग शुभकरण शुभवार शुभयोग शुभकरण शुभतिथि शुभनक्षत्रयुक्तायाम् एवं गुणविशेषविशिष्टायां शुभतिथौ मम उपात्तदुरितक्षेत्रद्वारा श्रीपरमेश्वरप्रीत्यर्थम् अनादि अविद्यावासनया प्रवर्तमाने अस्मिन् महति संसारचक्रे विचित्राभिः कर्मगतिभिः विचित्रासु अनेकासु पशुपक्षिमृगादियोनिषु पुनः पुनः अनेकधा जनित्वा केनापि पुण्यकर्मविशेषण इदानीन्तन मनुष्ये द्विजन्मविशेषं प्राप्तवतोः हरीशनामधेयस्य मीनराशौ जातस्य रविकुमारनामधेयस्य हस्तानक्षत्रे कन्याराशौ जातस्य प्रसन्नानाम्याः हस्तानक्षत्रे कन्याराशौ जातस्य कविता श्रीडीनामधेयस्य श्रवणानक्षत्रे मकरराशौ जातस्य जीवन्नामधेयस्य उत्तराषाढानक्षत्रे मकरराशौ जातस्य सन्तोषकुमारनामधेयस्य पूर्वाभाद्रानक्षत्रे कुम्भराशौ जातस्य शालिनी नाम्याः उत्तराभाद्रानक्षत्रे कुम्भराशौ जातस्य वसन्तकुमारनामधेयस्य रोहिणीनक्षत्रे वृषभराशौ जातस्य मञ्जुनाथनामधेयस्य मघानक्षत्रे सिंहराशौ जातस्य मञ्जुनाथनामधेयस्य मघानक्षत्रे सिंहराशौ जातस्य लक्ष्मीनाम्याः अश्विनीनक्षत्रे मेषराशौ जातस्य भीमप्पनामधेयस्य धनुराशौ जातस्य वसवराजनामधेयस्य मघानक्षत्रे सिंहराशौ जातस्य सुरेखा पूजारी नाम्याः विशाखानक्षत्रे वृश्चिकराशौ जातस्य भीमेश कुल्लूर्नामधेयस्य मघानक्षत्रे सिंहराशौ जातस्य मुक्ता नाम्याः मघानक्षत्रे सिंहराशौ जातस्य सुरेश नामधेयस्य शतभिषानक्षत्रे कुम्भराशौ जातस्य सिद्धलिङ्गय्यनामधेयस्य कुम्भराशौ जातस्य सदानन्दनामधेयस्य उत्तराभाद्रानक्षत्रे मीनराशौ जातस्य गीतानाम्याः भरणीनक्षत्रे मेषराशौ जातायाः कमलानाम्याः पुष्यानक्षत्रे कर्काटकराशौ जातस्य वर्णिका मञ्जुनाथनायकनामधेयस्य मृगशिरानक्षत्रे वृषभराशौ जातस्य
रशीकनामधेयस्य अनुराधाकृतवृष्टिकनाशोजातस्य वीरेश मुरिगेप्पकोट्याणनामधेयस्य शुभनक्षत्रे शुभराशोजातस्य पुट्टस्वामिनामधेयस्य स्थानकृते ज्ञानाशोजातस्य तन्विश्रीनाम्याः उत्तराभाद्रानक्षत्रे वीरराशोजातायाः नन्दीश नामधेयस्य शतभिषानक्षत्रे कुम्भराशोजातस्य बसवण्डनामधेयस्य मूलानक्षत्रे धनुराशोजातस्य श्रुतीनाम्याः धनिष्ठानक्षत्रे कुम्भराशोजातस्य जातायाः गोविन्दबाबुनामधेयस्य कुम्भराशोजातस्य सन्ध्यानाम्याः कुम्भराशोजातायाः धनुर्जीनाम्याः मीनराशोजातायाः प्रियानाम्याः मेषराशोजातायाः रञ्जितनामधेयस्य चित्तानक्षत्रे द्वाराशोजातस्य देवी बसवनगौडपाटीलनामधेयस्य शतभिषानक्षत्रे कुम्भराशोजातस्य नागभूषणय्यनामधेयस्य अनुराधानक्षत्रे वृश्चिकराशोजातायाः नवीनकुमारनामधेयस्य अनुराधानक्षत्रे वृश्चिकराशोजातायाः लोकप्पनामधेयस्य भरणीनक्षत्रे मेषराशोजातस्य विजयकुमारनामधेयस्य भरणीनक्षत्रे मेषराशोजातस्य मञ्जुनाथमृत्युञ्जय चौधरीनामधेयस्य शुभनक्षत्रे शुभराशोजातस्य दीक्षितनामधेयस्य धनिष्ठानक्षत्रे कुम्भराशोजातस्य बालचन्द्रनामधेयस्य मूलानक्षत्रे धनुराशोजातस्य दुर्गदनामधेयस्य कुम्भराशोजातस्य वेणुगोपालनामधेयस्य मृगशिरानक्षत्रे मिथुनराशोजातस्य लिङ्गप्पनामधेयस्य मूलानक्षत्रे धनुराशोजातस्य शिवम्मानाम्याः चित्तानक्षत्रे तुलाराशोजातायाः रेष्मानाम्याः स्वातिनक्षत्रे तुलाराशोजातायाः पूजा सरगमनाथनामधेयस्य उत्तराफल्गुनीनक्षत्रे ज्ञानाशोजातस्य प्रशान्तनामधेयस्य उत्तरानक्षत्रे ज्ञानाशोजातस्य जयश्रीनामधेयस्य उत्तराषाढानक्षत्रे मकरराशोजातस्य तुकारामनामधेयस्य विशाखानक्षत्रे तुलाराशोजातस्य कृष्णमूर्तिनामधेयस्य मिथुनराशोजातस्य वीरणगौडपाटीलनामधेयस्य वृषभराशोजातस्य शशिकुमारनामधेयस्य मकरराशोषणानक्षत्रे जातस्य गोविन्दस्वामिनामधेयस्य शतभिषानक्षत्रे कुम्भराशोजातस्य वीणावेङ्कटेशनामधेयस्य शतभिषानक्षत्रे कुम्भराशो रोहिणीनक्षत्रे वृषभराशोजातायाः प्रवीण आचार्यनामधेयस्य स्वातिनक्षत्रे तुलाराशोजातस्य अक्षता आचार्यनामधेयस्य आश्लेषानक्षत्रे कर्काटकराशोजातस्य मंजुनाथ आचार्यनामधेयस्य स्थानक्षत्रे कन्याराशोजातस्य गीता आचार्यनामधेयस्य भरणीनक्षत्रे मेषराशोजातस्य गीताञ्जलिनाम्याः पुष्यानक्षत्रे कर्काटकराशोजातस्य श्वेतानाम्याः सिंहराशोजातस्य पुब्बानक्षत्रे जातस्य मलसिद्धहादप्पकाम्बळनामधेयस्य अनुराधानक्षत्रे वृश्चिकराशोजातस्य शिवकुमारय्य श्रीमठनामधेयस्य मूलानक्षत्रे धनुराशोजातस्य जगदीशनामधेयस्य मकरराशोजातस्य प्रशान्तकुमारनामधेयस्य स्वातिनक्षत्रे तुलाराशोजातस्य देवेन्द्रप्प नामधेयस्य मघानक्षत्रे सिंहराशोजातस्य गिरीशनामधेयस्य धनिष्ठानक्षत्रे कुम्भराशोजातस्य बसवराजनामधेयस्य उत्तराभाद्रानक्षत्रे वीरराशोजातस्य तिप्पस्वामीनाम्याः नामधेयस्य देवतीर्थितवीरराशोजातस्य महातीर्थेशनामधेयस्य उत्तराफल्गुनीनक्षत्रे सिंहराशोजातस्य वेङ्कटेशनामधेयस्य मृगशिरानक्षत्रे वृषभराशोजातस्य श्यामलभास्करनामधेयस्य आर्द्रानक्षत्रे मिथुनराशोजातस्य भानुप्रियानाम्याः हस्तानक्षत्रे कन्याराशोजातस्य अम्बिकानाम्याः कृत्तिकानक्षत्रे मेषराशोजातस्य जगन्नाथनायकनामधेयस्य आश्लेषानक्षत्रे कर्काटकराशोजातस्य श्रीनिवासनामधेयस्य श्रवणानक्षत्रे मकरराशोजातस्य विजयीनामधेयस्य मुसल्लीनामधेयस्य अनुराधानक्षत्रे वृश्चिकराशोजातस्य आकाशनामधेयस्य कृत्तिकानक्षत्रे मेषराशोजातस्य पवनकुमारनामधेयस्य रेवतीनक्षत्रे नीरराशोजातस्य योगेश्वरनामधेयस्य गोविन्द धनुराशोजातस्य चेतनपाटीलनामधेयस्य भरणीनक्षत्रे मेषराशोजातस्य मोहनकुमारनामधेयस्य पूर्वाषाढानक्षत्रे कुम्भराशोजातस्य उद्वानक्षत्रे सिंहराशोजातस्य प्रशान्तलोकापुरनामधेयस्य अश्विनीनक्षत्रे मेषराशोजातस्य अनुषानाम्याः अश्विनीनक्षत्रे मेषराशोजातस्य राघवेन्द्रनामधेयस्य चित्तानक्षत्रे तुलाराशोजातस्य रञ्जितनामधेयस्य कृत्तिकानक्षत्रे मेषराशोजातस्य चन्द्रशेखरनामधेयस्य रेवतीनक्षत्रे वीरराशोजातस्य विनोदानाम्याः शुभनक्षत्रे शुभराशोजातायाः सतीशनामधेयस्य शतभिषानक्षत्रे कुम्भराशोजातस्य
निश्रीमप्पनामधेयस्य निशीमप्पनामधेयस्य पूर्वाभाद्रानक्षत्रे कुम्भराशोजातस्य लक्ष्मणनामधेयस्य मंजुनाथनामधेयस्य अश्विनक्षत्रे मेषराशोजातस्य श्रीरञ्जनीनाम्न्याः श्रीरञ्जनीधन्यानाम्न्याः उत्तराभाद्रानक्षत्रे मीनराशोजातस्य मंजुनाथनामधेयस्य अनुराधानक्षत्रे श्रीराशोजातस्य शिल्पानाम्न्याः पुष्यानक्षत्रे कर्काटकराशोजातस्य चन्द्रकला सीपीनामधेयस्य रोहिणी नक्षत्रे वृषभराशोजातस्य राजेश्वरीनाम्न्याः पुष्यानक्षत्रे कर्काटकराशोजातस्य राजशेखरनामधेयस्य अनुराधानक्षत्रे वृश्चिकराशोजातस्य हर्षितानाम्न्याः पुष्यानक्षत्रे कर्काटकराशोजातस्य श्रवणदेवाडिगनामधेयस्य रोहिणी नक्षत्रे वृषभराशोजातस्य प्रशान्तदेशीनागौडनामधेयस्य श्रवणानक्षत्रे वृषभराशोजातस्य रुद्रस्वामी रुद्रम्मनामनाम्न्याः स्वाति नक्षत्रे तुलाराशोजातस्य नेत्रावतीनाम्न्याः अनुराधानक्षत्रे वृश्चिकराशोजातायाः रामकृष्णानामधेयस्य अनुराधानक्षत्रे वृश्चिकराशोजातस्य स्वातीनाम्न्याः श्रवणानक्षत्रे वक्रराशोजातायाः विघ्नेश्वरनामधेयस्य पुष्यानक्षत्रे कर्काटकराशोजातस्य हर्षितानाम्न्याः पुनर्वसुनक्षत्रे धनुराशोजातस्य रागिणीनाम्न्याः चित्तानक्षत्रे कन्याराशोजातायाः हेमलतानाम्न्याः पुष्यानक्षत्रे कर्काटकराशोजातायाः शिवरामनामधेयस्य श्रवणानक्षत्रे वक्रराशोजातस्य रमेशजीनामधेयस्य भरणीनक्षत्रे मेषराशोजातस्य आशुमोहननामधेयस्य हस्तानक्षत्रे कन्याराशोजातस्य श्वेतानाम्न्याः पुब्बानक्षत्रे पुनर्वसुनक्षत्रे मिथुनराशोजातस्य रविकुमारनामधेयस्य शुभनक्षत्रे शुभराशोजातस्य श्रीनिवासनामधेयस्य स्वातिनक्षत्रे तुलाराशोजातस्य राजीव महानंदरेड्डिनामधेयस्य हस्तानक्षत्रे कन्याराशोजातस्य प्रमोदनामधेयस्य अश्विनक्षत्रे वेदराशोजातस्य लक्ष्मीनाम्न्याः मृगशिरानक्षत्रे मिथुनराशोजातायाः पुनीतकुमारनामधेयस्य हस्तानक्षत्रे कन्याराशोजातस्य मधुनाम्न्याः उत्तराभाद्रानक्षत्रे मीनराशोजातस्य मुरुगनामधेयस्य सिंहराशोजातस्य ललितानाम्न्याः मेषराशोजातायाः भरणीनक्षत्रे धन्वितानाम्न्याः भरणीनक्षत्रे मेषराशोजातस्य जातायाः पूर्णिमानाम्न्याः हस्तानक्षत्रे कन्याराशोजातायाः वैष्णवीनाम्न्याः रोहिणीनक्षत्रे वृषभराशोजातायाः वैद्यनाथनामधेयस्य मृगशिरानक्षत्रे वृषभराशोजातायाः शरद्राजनामधेयस्य कन्याराशोजातस्य जनन्नामधेयस्य उत्तराषाढानक्षत्रे मकरराशोजातायाः निरीक्षानाम्न्याः अनुराधानक्षत्रे सतीश बसवन्तकारतगनामधेयस्य कुम्भराशोजातस्य प्रमोदनामधेयस्य पूर्वाभाद्रानक्षत्रे कुम्भराशोजातस्य मंजुनाथनामधेयस्य उत्तरानक्षत्रे कन्याराशोजातस्य अमृतानाम्न्याः अमृता प्रशान्तपत्तरनामधेयस्य विशाखानक्षत्रे तुलाराशोजातस्य प्रशान्त अशोकपत्तरनामधेयस्य मूलानक्षत्रे धृतराशोजातस्य मदन्नायकनामधेयस्य सिंहराशोजातस्य सन्तोषनामधेयस्य ज्येष्ठानक्षत्रे श्रीराशोजातस्य भाग्यम्नाम्न्याः धनुराशोजातायाः रञ्जितानामधेयस्य चित्तानक्षत्रे तुलाराशोजातस्य भल्लेशनामधेयस्य चन्द्रान् शुभनक्षत्रे शुभराशोजातस्य मोहनगौडनामधेयस्य उब्बानक्षत्रे सिंहराशोजातस्य सुमोदभट्टनामधेयस्य रोहिणीनक्षत्रे वृषभराशोजातस्य सुनीलनामधेयस्य कुम्भराशोजातस्य श्वेतानाम्न्याः स्वातिनक्षत्रे तुलाराशोजातस्य अरुणकुमारनामधेयस्य वेशनाशोजातस्य वसन्तकुमारनामधेयस्य रोहिणीनक्षत्रे वृषभराशोजातस्य शङ्करहोळीनामधेयस्य मीनराशोजातस्य हेमलतानाम्न्याः पुष्यानक्षत्रे कर्काटकराशोजातस्य विनायकनामधेयस्य रोहिणीनक्षत्रे वृषभराशोजातस्य तारानाम्न्याः भरणीनक्षत्रे मेषराशोजातायाः महेशनामधेयस्य सिंहराशोजातस्य अक्षेत्रकुमारनामधेयस्य अनुराधानक्षत्रे वृश्चिकराशोजातस्य रविनामधेयस्य चित्तानक्षत्रे तुलाराशोजातायाः मंजुनाथनामधेयस्य सिंहराशोजातस्य रेणुकाकलहाळनामधेयस्य तुलाराशोजातस्य प्रसन्नानाम्न्याः हस्तानक्षत्रे कन्याराशोजातायाः यमजी सतीशनामधेयस्य कुम्भराशोजातस्य बीएस शरवणनामधेयस्य श्रवणानक्षत्रे मकरराशोजातस्य सिद्धय्यनामधेयस्य कुम्भराशोजातस्य
युवराजनामधेयस्य ज्येष्ठार्कृते श्रीगणाशोजातस्य श्रीकान्तनामधेयस्य अनुराधार्कृते श्रीगणाशोजातस्य पुष्पानाम्याः कन्याराशोजातायाः पवित्रानाम्याः शुभनक्षत्रे शुभराशोजातायाः रेखानाम्याः मृगशिरानक्षत्रे वृषभराशोजातायाः शिवकर्णनामधेयस्य शुभनक्षत्रे शुभराशोजातस्य तिम्मराजप्रामधेयस्य तुलाराशोजातस्य अरुणानाम्याः मेषराशोजातायाः राधानाम्याः हस्तानक्षत्रे कन्याराशोजातायाः ईरण्यमल्लय्य मठपतिनामधेयस्य अश्विनीनक्षत्रे मेषराशोजातस्य मंजुनाथनामधेयस्य मीनराशोजातस्य गिरीशमहादेवप्पसालीनामधेयस्य पुष्यानक्षत्रे कर्काटकराशोजातस्य दिव्यज्योतिगिरीशनामधेयस्य मूलानक्षत्रे धनुराशोजातस्य विनिश्री कर्केटिनामधेयस्य रोहिणीनक्षत्रे वृषभराशोजातस्य सौभाग्यशङ्करनामधेयस्य पूर्वाभाद्रानक्षत्रे कुम्भराशोजातस्य पूर्णिमानाम्याः कन्याराशोजातायाः धनलक्ष्मी दियानामधेयस्य उत्तराभाद्रानक्षत्रे मीनराशोजातायाः विश्वनाथनामधेयस्य शतभिषानक्षत्रे कुम्भराशोजातस्य रेणुकानाम्याः शतविधानक्षत्रे कुम्भराशोजातस्य सन्दीपनामधेयस्य उत्तराषाढानक्षत्रे मकरराशोजातस्य पिंटू सोमो जदे जाधवनामधेयस्य कन्याराशोजातस्य सर्वेषां सहकुटुम्बस्य इष्टकाम्यार्थफलसिद्ध्यर्थम् मल्लिकार्जुन नामधेयस्य मघानक्षत्रे सिंहराशोजातस्य मंजुलानाम्याः मघानक्षत्रे सिंहराशोजातस्य गुरप्पनामधेयस्य मूलानक्षत्रे धनुराशोजातस्य विजयकुमारनामधेयस्य वृषभराशोजातस्य अंबिकानामधेयस्य उत्तराफल्गुनीनक्षत्रे कन्याराशोजातायाः हुसैनीनाम्याः आश्लेषानक्षत्रे कर्काटकराशोजातस्य शशिकुमारनामधेयस्य आर्द्रानक्षत्रे अनुराधानक्षत्रे कुम्भराशोजातस्य पृथ्वीनाम्याः आश्लेषानक्षत्रे कर्काटकराशोजातस्य चिदम्बरनामधेयस्य मघानक्षत्रे सिंहराशोजातस्य अश्विनी BS नामधेयस्य भरणीनक्षत्रे मेषराशोजातस्य पद्मिनी यस्राव नामधेयस्य पुनर्सूर्नक्षत्रे कर्काटकराशोजातस्य रङ्गराजनामधेयस्य चित्तानक्षत्रे तुलाराशोजातस्य नरसिंहमूर्तिनामधेयस्य उत्तरानक्षत्रे कन्याराशोजातस्य विश्वनाथनामधेयस्य रोहिणीनक्षत्रे वृषभराशोजातस्य यशवन्तनामधेयस्य उत्तराषाढानक्षत्रे मकरराशोजातस्य उषाढीनामधेयस्य कृत्तिकानक्षत्रे वृषभराशोजातस्य पावनी गौडनामधेयस्य उत्तरानक्षत्रे कन्याराशोजातायाः पूजित गौडनामधेयस्य हस्तानक्षत्रे कन्याराशोजातस्य सर्वेषां सहकुटुम्बस्य इष्टकाम्यार्थफलसिद्ध्यर्थम् सर्वेषां सहकुटुम्बानाम् इष्टकाम्यार्थफलसिद्ध्यर्थं श्रीबसवेश्वरस्य पूर्णानुग्रह पूर्णप्रदानसिद्ध्यर्थम् विशेषतः सर्वेषाम् आस्तिकभक्तमहाजनानां सपुत्रः पुत्रिकयोः सभ्रातृकयोः साश्रितबन्धुजनवर्गयोश्च जन्माभ्यासात् जन्मप्रभृति एतत्क्षणपर्यन्तम् बाल्ये वयसि कौमारे यौवने वार्धकेषु च जाग्रत्स्वप्नसुप्ति अवस्थासु मनोवाक्काय कर्मेन्द्रियज्ञानेन्द्रियव्यापारैः कामक्रोधलोभमोहमदमात्सर्यादिभिः सम्भावितानाम् अस्मिन् जन्मनि पूर्वजन्मनि जन्मजन्मान्तरेषु च ब्रह्महत्यासुरापानस्वर्णस्तेज गुरुतत्पगमोद्भूतानां समरूपपातकानां निक्षिप्तायाः शरणागतायाः प्रव्राजितायाः संसर्गनिमित्तानाम् असत्प्रतिग्रहवृक्षच्छेदधान्यरौप्यपुरस्तेज शूद्रप्रेष्यत्व अन्तहीनसख्य सुतत्यागदारविक्रय मातृद्रोह पितृद्रोह गुरुद्रोह स्वामिद्रोह कृतघ्नत्वनिष्ठुरभाषणक्षेत्रहरणादि आतताजित्वदोषपरिहारार्थम् दत्तापहरण प्रेष्यत्व विघातन परवञ्चन परनिन्दन परधन परदारापहरण मांसादि निषिद्धभक्षणनिमित्तानां कारकश्च पञ्चमहायज्ञादि अकरणनिमित्तानां महापातकानाम् अधिपातकानाम् उपपातकानां समपातकानां सङ्कलीकरणानां फलिनीकरणानाम् अपात्रीकरणानां जातिभ्रंशकरणानां प्रकीर्णकानां जाग्रतः सकृत्कृतानाम् अज्ञानतश्च अभ्यस्तानां निरन्तराभ्यस्तानां चिरकालाभ्यस्तानाम् एवं नवानां नवविधानां बहूनां बहुविधानां सर्वेषां पापानाम् अपरोधनार्थं
महादेवादीनां प्रसारसिद्ध्यर्थम् आदित्यात्मकश्रीरुद्रप्रसारसिद्ध्यर्थम् शरीरे वर्तमानवर्तिष्यमाण समस्तरोगपीठपरिहारद्वारा क्षिप्र आरोग्यसिद्ध्यर्थम् इष्टदेवता कुलदेवता प्रसारसिद्ध्यर्थम् प्रसादेन करिष्यमाणकर्मणः अतिशयफलसिद्ध्यर्थं परेः कृतक्रियमाण करिष्यमाण सकलमन्त्रतन्त्रयन्त्रौषधविषचूर्णप्रयोग कृत्याजनितसकल उपद्रवशान्त्यर्थम् आध्यात्मिकादिदैविकादिभौतिक नवनवजनिततापत्रजनिवर्त्यर्थं गृहे वसदां द्विपदां चतुष्पदां च नीरोग्यशतायुष्यसिद्ध्यर्थं पुत्रपौत्रधनधान्यतेजो लक्ष्म्यादिसकलसम्पत्समृद्ध्यर्थं श्रीबसवेश्वरक्षेत्रे सान्निध्याभिवृद्धिपूर्वक नित्योत्सव पक्षोत्सव मासोत्सव संवत्सरोत्सवादीनां दिने दिने अभिवृद्ध्यर्थं क्षेत्रे कृत जीर्णोद्धारकार्यः निर्विघ्नैर् क्षेत्रे संकल्पित जीर्णोद्धारकार्यः निर्विघ्नेन परिसमाप्त्यर्थं श्रीबसवेश्वरस्य पूर्णानुग्रह पूर्णप्रसारसिद्ध्यर्थं श्रीपरमेश्वरप्रीत्यर्थम् आचार्यद्वारा अतिरुद्रमहाजागमः प्रायश्चित्तमङ्गल शिवाराधनं कर्म करिष्ये। ॐ भद्रं कर्णे विष्णुनुजानुदेवाः भद्रं पश्येमाक्षभिर्जत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेव देवहितं जदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिश्शान्तिश्शान्तिः। ॐ नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराजीगणन्ताय विघ्ननाशिने शिवसुधाय श्रीवरदमूर्तये नमः। नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यो मत्सस्पिञ्जराय त्रिशीवदे पथीलामृते नमो नमो भृषाय विद्याधिरेग्दामृते नमो नमो हरिकेशाय पञ्चमेष्टामृते नमो नमो भवस्तेति जगतामृते नमो नमो रुद्राजात्ताविने क्षेत्राणामृते नमो नमः श्वेतायाहंत्याजवनामृते नमो नमो रोहिताय स्थपतये वृक्षाणामृते नमो नमो मन्त्रिणे पाणिजाक्षाणामृते नमो नमो भुवन्तदे मार्गस्त्राजूषधीनामृते नमो नमः उच्चैर्घोषाजाक्रन्दते वृत्तीनामृते नमो नमः कविताय धारते सत्त्वनामृते नमः नमः सहमानामृते नमो नमः कुभाय निषङ्गिणे अस्तेनामृते नमो नमो निषङ्गिण इषुतिमते तस्कराणामृते नमो नमो वञ्चने वदन्तुदेस्ताजूनामृते नमो नमो खेतवे कृतनाजान्यानामृते नमो नमः सगाविभ्यो जिहागुंसुभ्यो मुष्ठातामृते नमो नमो शिवभ्यो रक्तञ्जलध्वप्रगन्तानामृते नमो नमः उष्णीषिणे गिरिचरालकुरुञ्चानामृते नमो नमः इषुमध्योरन्नादिभ्यष्टभो नमो नमः आनन्दानेभ्यः प्रतिदधानेभ्यष्टभो नमो नमः आदिच्छद्भ्यो विसृजद्भ्यष्टभो नमो नमो अस्यद्भ्यो विद्युद्भ्यश्च भो नमो नमः आसीनेभ्यश्च भो नमो नमः सुमद्भ्यो जाग्रद्भ्यश्च भो नमो नमस्तिष्ठद्भ्यो धामद्भ्यश्च भो नमो नमः सभाभ्यश्च भो नमो नमो अश्वेभ्योऽष्टपदिभ्यश्च भो नमः नमः व्याधिनेभ्यो विद्युन्देभ्यश्च भो नमो नमो गणाभ्यश्च भो नमो नमो गच्छेभ्यो गच्छपदिभ्यश्च भो नमो नमो व्रातेभ्यो व्रातपदिभ्यश्च भो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विष्णुरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यस्सेनानिभ्यश्च वो नमो नमः क्षत्रभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः कुण्डिभ्येभ्यो निषादेभ्यश्च वो नमो नमः ईशोकृभ्यो नग्रभ्यश्च वो नमो नमो मृदुभ्यश्च वनिभ्यश्च वो नमो नमश्चभ्यश्च वदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शुचिकण्ठाय च नमः कपर्दिने च व्युत्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिविष्टाय च नमो नीलिष्टमाय च सुपते च नमो अकृष्णाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो प्रियाय च प्रथमाय च नमः आसवेताजिराय च नमः शीघ्रजाय च शेभ्याय च नमः ऊर्जाय च वस्पुञ्जाय च नमः स्रोतस्याय च दीप्त्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वरदाय च नमो मध्यमाय च परुद्भाय च नमो दिमन्याय च बुद्धिजाय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः पूर्वल्याय च खल्याय च नमः श्लोक्याय च सान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आशुरथाय च नमः शूराय च वधिन्दते च नमो वर्मिणे च वरूथिने च नमो ब्रह्मिणे च वचने च नमः श्रुताय च
श्रुतसेनाय नमो दुन्दुभ्याय हन्याय नमो धृष्टवेद प्रवर्षाय नमो दूताय प्रहिताय नमो संगणेते विमले नमस्ति कृष्णेश वेदाग्ने नमस्वायुधाय च सुधन्वरे नमस्कृत्याय नमथ्याय नमः काट्याय नमोत्याय नमस्तूत्याय सरस्याय नमो आद्याय च वैशन्ताय नमः कूप्याय नामत्याय नमो वर्षाय नामृषाय नमो मेघ्याय विद्युत्याय नम ईध्याय नार्प्याय नमो वात्याय च रेष्मिजाय नमो वास्तव्याय नमस्कृपाय नमः सोमाय च रुद्राय नमस्ताम्राय च अर्णाय नमः शृङ्गाय च पशुपतये नमो उग्राय च भीमाय च नमो उग्रेभ्याय च दूरेभ्याय नमो हन्त्रे च हनीयसे नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे नमः शङ्कराय च मयस्कराय नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कोण्याय च नमः पार्याय च पार्याय च नमः स्मरणाय च उत्तरणाय च नमः आतार्याय च आद्याय च नमः शिष्याय च भेन्याय च नमः सुकृत्याय च प्रवाक्ष्याय च नाम एरण्याय च प्रपथ्याय च नमः किंशिलाय च क्षीणाय च नमः कवर्धने च मनस्तुते च नमो गोष्ठ्याय च गृह्याय च नमः स्तुत्याय च केष्ट्याय च नमः काट्याय च गह्वरेष्ठाय च नमो ओक्षदय्याय च निवेष्ठाय च नमः पादुर्याय च तदस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय लोर्प्याय च नमः ऊर्व्याय च शून्याय च नमः शून्याय च पर्णसद्याय च नमो पुरमाणाय च विघ्नते च नमः आक्षिरते च प्रक्षिरते च नमो किरिकेभ्यो दिवानामृतेभ्यो नमो क्षीणकेभ्यो नमो जिन्मुखेभ्यो नमः आनहतेभ्यो नमः आनियुक्तेभ्यः ॐ शान्ति शान्ति शान्तिः ॐ सहस्राणि सहस्रधा बाहुवोस्तव हेतुः तासामीठा नो भगवः पराजितामुखाकृति सहस्राणि सहस्रशौर्ये रुद्राणि भूम्यां तेषागुं सहस्रजोदने धन्वार्मसि ॐ भूर्भुवस्वरों साम्प्रदाशिवरुद्राय नमः आवाहयामि आवाहित साम्प्रदाशिवरुद्राय नमः ध्यानं समर्पयामि आवाहनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि स्नानं करिष्ये ॐ नमो भगवते रुद्राय हरिः ॐ नमस्ते रुद्रमञ्जवकुतो दैशते नमः नमस्ते अस्तधन्वने बाहुभ्यावते नमः यात इषु शिवतमाजुं बभूवते नमः शिवासरव्याजातपतजानो रुद्रुणया याते रुद्रशिवासरूरहोरापापकाशनी तजारस्तनवाशन्तमजागिरिशं ताभिराकरीः याविषं गिरिशन्तहस्ते वर्षत्तमे शिवां गिरित्रतां कुर्वाहिकुं प्रियस्पृशं जगत् शिवे नवतसा स्वागिरीशाच्छावरामति यथा नस्त्रवमिज्जगनयक्ष्मकं सुमना असत् अध्यबोधसधिभक्ता प्रथमो नैव्योऽभिषक् अहेगश्च सर्वान्निम्बरं सर्वा अष्टजाधान्यः असौ यस्ताम्रो अरुणवतवभ्रुसुमङ्गलः ये ते मागुं रुद्राभितो दिक्षुशिराः सहस्रशो वैनागुम्भेणीवः असौ योगदर्पणनीलग्रीवो विलोकः उदैनं गोपा अदृशन्नदृशन्नदहार्यः उदैनं विश्वाभूतादिकृष्णोदयामिनः नमो अश्वनीलग्रीवाय सहस्राक्षादिविरुहे अथो ये अस्तिरत्वारोहन्तेभ्यो करन्नवः प्रमुञ्चदन्दनस्तौ चोरात्रचोद्यां याश्च ते हस्तैषवः पराता भगवोप अवतस्य तदुस्तकं सहस्राक्षरते सुधे निशीर्यसुजानां मुखादिवोनस्मराभ्वा विद्यन्धनुष्कवर्जिनो शुद्धोबाणमागुंसा अनेकं तस्तेर्व आभुरस्य निजङ्गतिः याते हे धर्मेणुत्तमहस्ते भगवते नमः प्रजास्मान विश्ववस्तुमलक्ष्मणाभुजा नमस्ते अस्माभिभाजानाय विष्णवे उभाभ्यां नमो बाहुभ्यां तवदन्दने परिते दन्दनो हेतुस्मान् मृणक्त्व विश्वतः अथो य इषुभिस्तवाने अस्मन्निधेषितं शम्भवे नमः नमस्ते भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकाराय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः नमो हिन्यबाहवे सैन्यान्ये दिशान्तप्रदेर्मोर्वोक्षेभ्यो हरिकेशेभ्यो नमस्वस्तिन्द्राय प्रसीदे ज्ञातरेज्ञानामृतेर्मोर्वो हरिकेशाजोर्विद्रेष्टानामृतेर्मोर्वोपहेत्यै जगतामृतेर्मोर्वोग्राजात्माने क्षेत्राणामृतेर्मोर्वस्तूताजां जागराणां पतजे नमो रोहिताय स्थपतजे वृक्षाणामृतेर्मोर्वो मन्त्रिणे प्राणिजारक्षाणामृतेर्मोर्वो कुरुन्धते वारिवस्त्रदायुषदेनामृतेर्मोर्वस्तैर्भोजाराक्षन्दते पत्तीनामृतेर्मोर्वक्ष्णवीताजामृतेर्मोर्वतते नमः नमस्वामानाय व्याधनामृतेर्मोर्वकुभाय निषङ्गिणे अस्तेनामृतेर्मोर्वो निषङ्गिण इकुतिवस्कराणामृतेर्मोर्वो वञ्चते परिवञ्चतयस्ताजूनामृतेर्मोर्वो चेरवे परिचरायान्यामृतेर्मोर्वस्कारुभ्यो दिशागुभ्यो स्त्रामृतेर्मोर्वो शिवभ्यो नक्तञ्जरभ्यो प्रगन्धानामृतेर्मोर्व उष्णीषिणे गृजलालकुञ्चानामृतेर्मोर्व शिशुमत्
प्राणेभ्यश्च वो नमो नमः आयुच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमः स्थिद्भ्यो विद्युद्भ्यश्च वो नमो नमः आसीनेभ्यश्च दानेभ्यश्च वो नमो नमः सुभ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः स्वावृद्भ्यश्च वो नमो नमः अश्वेभ्यो श्रवदिभ्यश्च वो नमः नमः आव्याधिनेभ्यो जिन्देभ्यश्च वो नमो नमः गुणाभ्यश्च मदेभ्यश्च वो नमो नमः क्षयभ्यो गृच्छपतिभ्यश्च वो नमो नमः प्रातेभ्यो प्रातपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः रूपेभ्यो स्वरूपेभ्यश्च वो नमो नमः महद्भ्याक्षुल्लकेभ्यश्च वो नमो नमः सिद्ध्यर्थेभ्यश्च वो नमो नमः रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यस्तेनाभ्यश्च वो नमो नमः क्षत्रभ्यः सङ्ग्रहेभ्यश्च वो नमो नमः सक्षभ्यो रथकारेभ्यश्च वो नमो नमः पुराणेभ्यः कन्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः ईशोकृभ्यो दन्नकृभ्यश्च वो नमो नमः मृगजभ्यश्च निभ्यश्च वो नमो नमः श्रभ्यश्च वदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये नमो नीलग्रीवाय च शितिकण्ठाय च नमः कर्णे तद्युत्तकेयाय च नमः सहस्राक्षाय च शतदन्तने च नमो गिरिजाय च शिपिपिष्टाय च नमो वीरस्तमाय च नमो ह्रस्वाय च वामनाय च नमो हरे नमः नमो वृद्धाय च संवर्धने च नमो गिरिजाय च प्रथमाय च नमः आश्रयजाय च नमः शीघ्रजाय च शीभ्याय च नमः ऊर्जाय च नमः सुन्द्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च निष्ठाय च नमः पूर्वजाय च वरदाय च नमो मध्यमाय च पदुभ्याय च नमो रजन्याय च बुद्ध्याय च नमः स्रोभ्याय च प्रतिसर्याय च नमो जाम्याय च क्षेम्याय च नमो मृगाय च खल्याय च नमः श्लोक्याय च धाम्याय च नमो ज्ञाय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आश्रयणाय च आश्रथाय च नमः शूराय च वृन्दते च नमो वर्मिणे च वरोधिने च नमो बिम्बिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुर्मुभ्याय च हम्याय च नमो विष्णवे च प्रवर्षाय च नमो दूताय च प्रहिताय च नमो सिंहने च विद्मते च नमस्तीक्ष्णे च वेदासने च नमः स्वायुधाय च सुषन्वने च नमः स्तुत्याय च रथ्याय च नमः कात्याय च नीत्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च दावत्याय च नमो वृषाय च दावृष्टाय च नमो मेघ्याय च विद्युत्याय च नमः ईभ्रजाय च दावत्याय च नमो वात्याय च रेश्मिजाय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमो ज्ञाय च भीमाय च नमो ग्रेवधाय च दूरेवधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय च नमः शम्भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवकराय च नमः तीर्थ्याय च कूल्याय च नमः भार्याय च भार्याय च नमः सुवर्णाय च उत्तरणाय च नमः आदाद्याय च आद्याय च नमः शस्याय च भेन्याय च नमः शिवत्याय च प्रवाह्याय च नमः इरण्याय च प्रपथ्याय च नमः शिवं विदा दक्षिणाय च नमः कवद्ने च पुरस्ते च नमो गोष्ठ्याय च गृह्याय च नमः सत्याय च केश्याय च नमः कात्याय च वरेष्ठाय च नमो हृदयाय च निवेष्ठ्याय च नमः पादुभ्याय च रदस्याय च नमः शुष्याय च हरत्याय च नमो लोत्याय च लोत्याय च नमः ऊर्जाय च सोम्याय च नमः स्पर्ण्याय च नमः सद्याय च नमो ब्रह्माणाय च विघ्नते च नमः आखिलते च प्रखिलते च नमो वक्किलिकेभ्यो देवानां हृदयेभ्यो नमो क्षीणकेभ्यो नमो जन्मकेभ्यो नमः आनिर्हतेभ्यो नमः आनीवत्केभ्यः द्रापे अन्धसत्पदे दरिद्रं नीललोहिता येषां पुरुषाणां येषां पशूनां अभे मारोभो येषां किञ्चनावरे यातेर्शिवातरो शिवा स्वाहवेदे शिवा रुद्रस्य भेदे रजामृदीवसे इमागुं रुद्राय तसे कृष्णे अक्षरद्वीराय प्रभरामहेवतिं यथा नश्चमसद्विपदे तत्श्रेष्ठुं पुष्टङ्ग्रामे अस्मिन्ननापुरं गणानोद्रोतनोमेस्पृक्षेद्वीराय प्रसादेवते यच्छन्दयोश्वरुराजयेता तदस्यामतमरुद्रप्रणीतौ मानोभान्तमुतमानोद्धकं मानोक्षन्दमुतमाक्षितं मानोपदेशधर्मोदपात्रं प्रजावान् शर्वोर्धनरीरिणः मानस्थोकेन जयमान आयुषिपानोपोषिमानो अश्वेश्वरीरिणः वीरान् मानो रुद्रभागोपधेरमित्रं गौरवतादेवते आरात्ते गोघ्नमूर्घ्ने क्षिरद्वीराय सुन्दमस्मे तेस्तु रक्षा च तो अधिजदेव ब्रूह्यथा च विश्रुमत्सद्विरहाः सुभिश्रुतङ्गर्तुनिवारं मृगन्नाभिमुग्रं मृडादिपुत्रेभ्यस्तमानोऽन्यन्ते अस्मनिवं सेनाः परिणो रुद्रस्य हेतुर्गुणक्परित्रेभ्यस्तुर्मद्रघाजोः अवस्थिरा भगवद्भक्तनश्वमेभ्यस्तोकायतनयावदय मीधुष्टमशिवतमशिवोर्स्वरामभ परमे वृक्ष आयुधं निधारकत्रिमुदार आदरविनाथं बिभ्रदागहि श्रीकीर्तिनविलोकितनमस्ते स्वगर्वः यास्ते सहस्रगं हेतयोऽन्यवस्मन्निमुदाः सहस्राणि सहस्राबाहुवोस्तव हेतुः सा स्वामीशानोभगवत्पराजीनावधागति सहस्राणि सहस्रजोदेवद्वारभूम्यां येषां सहस्रजोदेव संवात्मसि अस्मिन् महत्यर्णवेन्दरि
तच्चनोद्देष्टं वोर्धेर्धामि हर नमः पार्वती विपदे हर हर महादेव त्र्यम्बकं यदामहे सुगन्धिं पुष्टिवर्धनं गुरुवारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ये ते सहस्रमयसम्भाषा मृत्योपत्यान्तरे दानयज्ञस्य वाणिनाथुर्गानवैदामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मे पाहि सदाशिवो ओम शांति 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 महाभिषेकस्नानं समर्पयामि ओम युवं वस्त्राणि वीरसामदातेजवोर्च्छिद्रामन्दवोर्गाः अवातिरतमृतानि विश्वारतेन मित्राणाशतेथे वस्त्रजग्नं समर्पयामि यज्जोपवीतं परमं पवित्रं मृदापदेर्यत्सहरं पुरस्तात् आयुष्यमग्नं मृतमिन्द्रशुभ्रह्मज्जोपवीतं परमस्तेजः यज्जोपवीतार्थे पुष्पाक्षरान् समर्पयामि गन्धद्वारान्तरादृशामितपुष्टाङ्गरीषीम् ईश्वरीकं सर्वभूतानान्तामिहोपदेश्यं गन्धान् धारयामि अर्चित प्रार्चित प्रियमेधा सौवर्चितार्थन्पुत्रका उदपर्णधृष्णर्चिता अक्षरां समर्पयामि आजने च परागदूतारोहं लक्ष्मीः हृदाश्च पुण्डरीकाणुद्रस्य गृहा इमे पुष्पाणि च समर्पयामि नाम पूजां करिष्ये ओम वामाजी नमः ज्येष्ठाजी नमः रौद्री नमः काली नमः करवेगलनी नमः परवेगलनी नमः परप्रोथिनी नमः नवशक्ति पूजां समर्पयामि ओम नमो भगवते सर्वभूतात्मने सकलगुणसिद्धियुक्ताय योगाय योगपद्मपीठात्मने नमः पूर्णपीठं समर्पयामि स्वात्मसमस्तवजं तामद्य परमेश्वरारण्यापि भव्याशं मूर्त्या भावाह्याम्बिकं भूर्भुवस्वरों सशक्तिसाङ्गसायुधसमाहरसविमानसर्वालङ्कारवर्धश्री साम्बसदाशिवरुद्राणों भूर्भुवस्वरों आवाह्यामि आवाहितो भव स्थापितो भव सन्निहितो भव निरुद्धो भव अवगम्पितो भव प्रतीक्षणो भव व्याप्तो भव सुप्रसन्नवरदो भव क्षमस्नासान्निध्यं गुरु ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात् वामरे प्रभि पंक्तिश्चन्दादाशिवर्द्रोदेवता बिभ्रद्योर्भिकुठारं मृगभजवरो सुप्रसन्नो महेशः नानालङ्कारदीप्तं सरसितनिरजो व्याघ्रतन्मात्रवासाः ध्येयो मुक्तापरागा पृथर्सकलिता त्रिप्रभः पञ्चवक्त्रः त्र्यक्षः कोटिदकोटिघटिततुहिनरोच्चशिखरोत्तुङ्गमुनिः लं पृथिव्यात्मनेर्मगन्धमप्यामि आकाशात्मने पुष्पमप्यामि वायुवात्मने महाधूपमप्यामि धर्ममृतात्मने महानैवेद्यमप्यामि संसोमात्मने महाताम्बूलमसमर्पयामि गन्धादिपञ्चोपचारि सम्पूज्य सकलाराधनैस्वर्चितवस्तु द्वादशनामपूजां करिष्ये ओम महादेवाय नमः महेश्वराय नमः शंकराय नमः ऋषभध्वजाय नमः कृत्तिवासने नमः कामाङ्गनाशनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीपतये नमः रुद्राय नमः शिवाय नमः द्वादशनामपूजां समर्पयामि महागणाधीश्वराय नमः श्रीरामसदाशिवरुद्राय नमः धूपमाघ्रापयामि वनस्पतिसोत्पन्नगन्धाढ्यो धूपोत्तमः आघ्रे च सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् धूपमाघ्रापयामि साध्यमन्त्रगत्संयुक्तं बन्धेनाग्रहितं प्रजा दीपं ग्रहादेवेशात्त्रैलोक्यमहिरावः दीपं दर्शयामि नैवेद्यार्थे ओं विश्वात्मकर्षिः गायत्री छन्दस्विता तत्सवितुर्वरेण्यं भर्गो देवश्रीमहि धियो यो नः प्रचोदयात् अमृते भव सत्यं त्वत्तेन परिषञ्जामि साम्प्रदायवर्द्रामशिं महागणाधीश्वरानैवेद्यार्थेन नारिकेलखण्डं च कदलीफलन्दमहानैवेद्यन्निवेदयामि तत्सदमृतमस्तु अमृतोपस्रवते स्वाहा ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ ज्ञानाय स्वाहा ॐ दानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे स्वाहा कृपया प्रेक्ष्यतामध्य अमृतपानीयं समर्पयामि साम्बसदाशिवरुद्राय नमः महागणाधीश्वराय नमः समर्पिता अनिहेर्खण्डं च कदलीफलं च महानैवेद्यं विसर्जयामि तृप्तिरस्तु अधिकपुण्यफलप्राप्त्यर्थे वेदोक्तकर्पूरमङ्गलनीराजने नियोगः ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय मे नमो नमः भवे भवेनातिभवे भवस्वमान् भवोद्भवाय नमः
रक्षान् धारयामि। ॐ गणानां त्वा गणपतिं भवामहे कविं कवीनौपमश्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिस्तेनसादनं श्रीविघ्नेश्वराय नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकाराय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः। राजाधिराजाय प्रसह्यसाहिने नमोऽपजं मे ईश्वरवणाय कुम्भे सवे कामां कामकामाय मह्यं कामेश्वरो मे सर्वणो दधातु कुबेराय मे श्रवणाय महाराजाय नमः। पर्याप्त्यानन्दराजाय सर्वस्तोमोदिरात्र उत्तममहद्भवति सर्वस्याप्ति सर्वस्य सिद्धि सर्वमेव तेनाप्नोति सर्वं जगति यो वेदादौ स्वरः प्रोक्तो वेदान्तेन प्रतिष्ठितः तस्य प्रगतिलीनस्य यः परः स महेश्वरः। संवत्सराशुपुत्रैर्महिं महागणाधीश्वरः वेदोक्तं पुष्पाञ्जलिं समर्पयामि। यानि कानि च पापानि धर्मान्तर्गतानि च तानि तानि दृश्यन्ते प्रदक्षिणपदे पापोऽहं पापात्मात्मं पापात्मा पापं वः राहिमां भजादेव शरणागतवत्सल प्रदक्षिणनमस्कारादि सर्वोपचारपूजाः समर्पयामि। पश्चात् प्रसन्नपूजां करिष्ये। ॐ महादेवाय नमः महेश्वराय नमः शङ्कराय नमः वृषभध्वजाय नमः कृत्तिवासुदे नमः कामाङ्गनाशनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीपतये नमः रुद्राय नमः शिवाय नमः प्रसन्नपूजां समर्पयामि। प्रसन्नार्घ्यं समर्पयामि। सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः बालचन्द्राय नमः गजाननाय नमः महागणपते नमः प्रसन्नपूजार्घ्यं समर्पयामि। यस्य स्मृत्यादनामोक्त्या पूजाक्रियादिषु न्यूनं सम्पूर्णताञ्यादिस्यों देतमच्युतम् इतः पूर्वं प्राणबुद्धिदेहधर्माधिकारतः जाग्रत्सुप्तमस्तासु मनसा वाचा कर्मणास्ताभ्यां पद्भ्यामुदरेष्ठा यत्श्रुतं यत्कृतं यद्दत्तं यदुक्तं यदाचरितं तत्सर्वं ब्रह्मार्पणं भवतु। कायेन वाचा वृथेन्द्रियेण वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं वरस्मि सदाशिवायेति समर्पयामि। अनेन मङ्गलशिवाराधनकर्मणा श्रीपरमेश्वरः प्रीयतां तत्सद्ब्रह्मार्पणमस्तु। स्वस्ति श्रद्धां मेधां यशप्रज्ञां विद्यां बुद्धिं श्रीं बलम् आयुष्यं वीरमारोग्यं देहि मे परमेश्वरा। ॐ इडादेवहोर्मनुर्यज्जनेर्बृहस्पतिरुक्थामदानिषगुंसिषद्विश्वे देवासूक्तवाचः पृथिवीमातर्मामाहिगुंसेर्मधुमनिश्चे मधुजनिश्चे मधुभक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभानि पितरोऽनुमदन्तु। ॐ शान्तिः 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 हरिः ॐ।